देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः। स्वधायै स्वहायै नित्यमेव नमो नमः। ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः। स्वधायै स्वहायै नित्यमेव नमो नमः। ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः। स्वधायै स्वहायै नित्यमेव नमो नमः। ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः। स्वधायै स्वहायै नित्यमेव नमो नमः। ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः। स्वधायै स्वहायै नित्यमेव नमो नमः। ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः। स्वधायै स्वहायै नित्यमेव नमो नमः। ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः। स्वधायै स्वहायै नित्यमेव नमो नमः। ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः। स्वधायै स्वहायै नित्यमेव नमो नमः। ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः। स्वधायै स्वहायै नित्यमेव नमो नमः। ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः। स्वधायै स्वहायै नित्यमेव नमो नमः। ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः। स्वधायै स्वहायै नित्यमेव नमो नमः। ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः। स्वधायै स्वहायै नित्यमेव नमो नमः। ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः। स्वधायै स्वहायै नित्यमेव नमो नमः। ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः। स्वधायै स्वहायै नित्यमेव नमो नमः। ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः। स्वधायै स्वहायै नित्यमेव नमो नमः। ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः। स्वधायै स्वहायै नित्यमेव नमो नमः। ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः। स्वधायै स्वहायै नित्यमेव नमो नमः। ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः। स्वधायै स्वहायै नित्यमेव नमो नमः। ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः। स्वधायै स्वहायै नित्यमेव नमो नमः। ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः। स्वधायै स्वहायै नित्यमेव नमो नमः। ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः। स्वधायै स्वहायै
नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्यः एव च नमः। स्वधायै स्वहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्यः एव च नमः। स्वधायै स्वहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्यः एव च नमः। स्वधायै स्वहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्यः एव च नमः। स्वधायै स्वहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्यः एव च नमः। स्वधायै स्वहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्यः एव च नमः। स्वधायै स्वहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्यः एव च नमः। स्वधायै स्वहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्यः एव च नमः। स्वधायै स्वहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्यः एव च नमः। स्वधायै स्वहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्यः एव च नमः। स्वधायै स्वहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्यः एव च नमः। स्वधायै स्वहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्यः एव च नमः। स्वधायै स्वहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्यः एव च नमः। स्वधायै स्वहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्यः एव च नमः। स्वधायै स्वहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्यः एव च नमः। स्वधायै स्वहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्यः एव च नमः। स्वधायै स्वहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्यः एव च नमः। स्वधायै स्वहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्यः एव च नमः। स्वधायै स्वहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्यः एव च नमः। स्वधायै स्वहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्यः एव च नमः। स्वधायै स्वहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्यः एव च
नमः स्वधायै स्वहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्यः एव च नमः स्वधायै स्वहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्यः एव च नमः स्वधायै स्वहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्यः एव च नमः स्वधायै स्वहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्यः एव च नमः स्वधायै स्वहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्यः एव च नमः स्वधायै स्वहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्यः एव च नमः स्वधायै स्वहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्यः एव च नमः स्वधायै स्वहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्यः एव च नमः स्वधायै स्वहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्यः एव च नमः स्वधायै स्वहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्यः एव च नमः स्वधायै स्वहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्यः एव च नमः स्वधायै स्वहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्यः एव च नमः स्वधायै स्वहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्यः एव च नमः स्वधायै स्वहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्यः एव च नमः स्वधायै स्वहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्यः एव च नमः स्वधायै स्वहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्यः एव च नमः स्वधायै स्वहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्यः एव च नमः स्वधायै स्वहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्यः एव च नमः स्वधायै स्वहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्यः एव च नमः स्वधायै स्वहायै नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्यः एव च नमः स्वधायै स्वहायै नित्यमेव नमो नमः। ॐ देवताभ्यः
पितृभ्यश्च महायोगिभ्य एव च नमः। स्वधायै स्वहायै नित्यमेव नमो नमः। ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः। स्वधायै स्वहायै नित्यमेव नमो नमः। ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः। स्वधायै स्वहायै नित्यमेव नमो नमः। ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः। स्वधायै स्वहायै नित्यमेव नमो नमः। ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः। स्वधायै स्वहायै नित्यमेव नमो नमः। ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः। स्वधायै स्वहायै नित्यमेव नमो नमः। ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः। स्वधायै स्वहायै नित्यमेव नमो नमः। ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः। स्वधायै स्वहायै नित्यमेव नमो नमः। ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः। स्वधायै स्वहायै नित्यमेव नमो नमः। ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः। स्वधायै स्वहायै नित्यमेव नमो नमः। ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः। स्वधायै स्वहायै नित्यमेव नमो नमः। ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः। स्वधायै स्वहायै नित्यमेव नमो नमः। ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः। स्वधायै स्वहायै नित्यमेव नमो नमः। ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः। स्वधायै स्वहायै नित्यमेव नमो नमः। ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः। स्वधायै स्वहायै नित्यमेव नमो नमः। ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः। स्वधायै स्वहायै नित्यमेव नमो नमः। ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः। स्वधायै स्वहायै नित्यमेव नमो नमः। ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः। स्वधायै स्वहायै नित्यमेव नमो नमः। ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः। स्वधायै स्वहायै नित्यमेव नमो नमः। ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः। स्वधायै स्वहायै नित्यमेव नमो नमः। ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः। स्वधायै स्वहायै नित्यमेव
नमो नमः। ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः। स्वधायै स्वहायै नित्यमेव नमो नमः। ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः। स्वधायै स्वहायै नित्यमेव नमो नमः। ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः। स्वधायै स्वहायै नित्यमेव नमो नमः। ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः। स्वधायै स्वहायै नित्यमेव नमो नमः। ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः। स्वधायै स्वहायै नित्यमेव नमो नमः। ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः। स्वधायै स्वहायै नित्यमेव नमो नमः। ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः। स्वधायै स्वहायै नित्यमेव नमो नमः। ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः। स्वधायै स्वहायै नित्यमेव नमो नमः। ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः। स्वधायै स्वहायै नित्यमेव नमो नमः। ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः। स्वधायै स्वहायै नित्यमेव नमो नमः। ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः। स्वधायै स्वहायै नित्यमेव नमो नमः। ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः। स्वधायै स्वहायै नित्यमेव नमो नमः। ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः। स्वधायै स्वहायै नित्यमेव नमो नमः। ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः। स्वधायै स्वहायै नित्यमेव नमो नमः। ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः। स्वधायै स्वहायै नित्यमेव नमो नमः। ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः। स्वधायै स्वहायै नित्यमेव नमो नमः। एव च नमः। स्वधायै स्वहायै नित्यमेव नमो नमः। ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः। स्वधायै स्वहायै नित्यमेव नमो नमः। ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः। स्वधायै स्वहायै नित्यमेव नमो नमः। ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः। स्वधायै स्वहायै नित्यमेव नमो नमः। ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः। स्वधायै स्वहायै नित्यमेव नमो नमः।
ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः स्वधायै स्वहायै नित्यमेव नमो नमः। ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः स्वधायै स्वहायै नित्यमेव नमो नमः। ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः स्वधायै स्वहायै नित्यमेव नमो नमः। ॐ देवताभ्य पितृभ्यश्च महायोगिभ्य एव च नमः स्वधायै स्वहायै नित्यमेव नमो नमः।